जय श्री कुल देवता। पितृपक्ष का हर क्षण अपने पूर्वजों को याद कर उनके प्रति कृतज्ञता और श्रद्धा अर्पित करने का अवसर है। यह पितृ क्षमा याचना स्तोत्र हमारे उन पितरों से क्षमा मांगने का दिव्य माध्यम है जिनके प्रति हमसे जाने अनजाने में कोई भूल या अपराध हुआ हो। इस स्तोत्र के ये 11 पाठ श्रवण से पितृदोष शांत होता है, पूर्वजों का आशीर्वाद प्राप्त होता है और घर परिवार के रोग, शोक, दरिद्रता और संकट दूर होते हैं और घर में सुख समृद्धि का वास होता है। श्रद्धा और भक्ति से की गई यह क्षमा याचना पितरों के हृदय को प्रसन्न कर जीवन को दिव्यता से भर देती है। श्री पितृ क्षमा याचना स्तोत्रम्। विस्मृत्य वंश देवान् वै लज्जया संस्थितोऽस्म्यहं, क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्, यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्य सम्पत्तिं सन्तानां सुखमेव च, दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया, स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः, सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः, दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता, क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता, सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्, सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंश देवान् वै लज्जया संस्थितोऽस्म्यहं, क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्, यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्य सम्पत्तिं सन्तानां सुखमेव च, दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया, स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः, सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः, दत्तं मोक्षमधस्थेभ्यो मम वंश पितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता, क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता, सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्, सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च। दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया, स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता, क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता। सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च। दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया, स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता, क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता। सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च। दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया, स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च। दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया, स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता, क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता। सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च। दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया, स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता, क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता। सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं। क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेव समाश्रयात्। यद् कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च। दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया, स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं। कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। विस्मृत्य वंशदेवान् वै लज्जया संस्थितोऽस्म्यहं क्षम्यतां मे महान् दोषो मातामह पितामह। पितृभ्यः प्रणमाम्यद्य सर्वदेवसमाश्रयात् यत्कृत्यं कृतं पापं तदक्षं मम साधय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणैर्नित्यं तस्मात् तेषां नमोऽस्तु ते। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं पितृवन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमधस्थेभ्यो मम वंशपितामह। भूलं विगृह्य मोहाच्च यदि सेवां न कृतवता क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुत मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजाः। श्रीपितृक्षमायाचना स्तोत्रं श्रीपितृदेवार्पणमस्तु।